इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। सर्वसमावेशक वृद्धिं सुनिश्चेतुम् आर्थिक सुस्थितिस्थापनया सह सुदृढीकरणाय च अस्मिन् वर्षे सर्वकारः ऐतिहासिकाः निर्णयाः स्वीकृतवान् इति सूचना प्रसारण राज्यमन्त्री डॉ एल मुरुगनः उक्तवान्। घनीभूत कुहुज्झटिकया देशस्य उत्तरभागेषु सामान्य जीवनं बाधायमानमस्ति। कुहुच्छादित वायु गुणवत्तया न्यून दृश्यतायाः च कारणेन सार्धैकशत प्रायः विमानयानानि निरस्तानि। विदेशमन्त्री डॉ एस जयशंकरः ढाकानगरे बांग्लादेशस्य पूर्व प्रधानमन्त्रिणः बेगम खालिदा जिया इत्यस्याः अन्त्येष्टिक्रियायां भागम् अगृह्णात्। सीबीएसई इत्यनेन 10-12 कक्षयोः बोर्ड परीक्षाणां संशोधिततिथयः घोषिताः। अपि च परीक्षा पे चर्चा इत्येषः कार्यक्रमः इतिहासं रचयति। आगामी संस्करणाय 3 कोट्यधिकानि पञ्जीकरणानि सञ्जातानि सन्तीति अस्ति सूचना। अथ वार्ताः विस्तरेण। सूचना प्रसारण राज्यमन्त्री डॉ एल मुरुगनवर्यः अद्य अवदत् यत् अस्मिन् वर्षे सर्वकारः ऐतिहासिक अभिनव परिष्काराणां श्रृंखलां समारभत। या हि विकसित भारत 2047 इत्यस्य राष्ट्रिय यात्रायां महत्वपूर्णः अध्यायः अस्तीति। नवदेहल्यां भारत सर्वकारस्य आगामि वर्षस्य भारत एट 2026 इति पञ्चाङ्गस्य प्रकाशनं कुर्वन् सः अधोरेखितवान् यत् एतेषां परिष्काराणां स्पष्टोद्देश्यं समावेशिन्याः प्रगतेः सुनिश्चयेन सह आर्थिकदृष्ट्या देशस्य दीर्घकालीन विकासस्य सुस्थिरः आधारः स्थापनमस्ति। The theme of this year calendar इस वर्ष के कैलेंडर का विषय भारत 2026 है। ये हमारे माननीय प्रधानमंत्री के सेवा, सुशासन और समृद्ध भारत के आत्मविश्वास से भरे क्षण के दृष्टिकोण को दर्शाता है। यह एक ऐसे राष्ट्र को दर्शाता है जो अपनी पहचान में सुरक्षित, अपनी संस्थाओं में मजबूत और अपने दीर्घकालिक दृष्टिकोण में स्पष्ट है। in its long-term vision. अस्मिन् अवसरे सूचना प्रसारण सचिवः संजय जाजूः अवदत् यत् पञ्चाङ्गस्य विन्यासः अतीव सावधानतया परिकल्पितः अस्तीति। इस कैलेंडर का डिजाइन बहुत सावधानी पूर्वक तैयार किया गया है और यह वास्तव में सरकार की प्राथमिकताओं को दर्शाता है। यह भारत सरकार के संचार माध्यम के रूप में विकसित हुआ है। यह मात्र तिथियों और छुट्टियों की एक सूची नहीं है, बल्कि सावधानी पूर्वक तैयार किया गया एक वृतांत है जो भारत सरकार की प्राथमिकताओं, मूल्यों और उस दिशा को दृश्य और विषयगत रूप से प्रस्तुत करता है जिस दिशा में हमारे राष्ट्र को आगे बढ़ना चाहिए। देशस्य उत्तरभागेषु कुहकाच्छादनकारणात् अद्य रेल विमानसेवयोः सञ्चालनं प्रभावितमस्ति। रेल विभागस्य दिल्ली विभागानुसारं दिल्ली नगरं प्रति गच्छन्तः 50-तोऽधिकानि रेलयानानि विलम्बेन प्रचलन्ति। तथैव प्रतिकूल वायुगुणवत्तायाः कारणेन विमानयात्रा अपि प्रभाविता अस्ति। सार्धैकशत प्रायः विमानयानानि निरस्तान्यपि। बुधवासरे ढाकानगरस्य माणिक मिया एवेन्यू इत्यत्र सहस्रशः शोकाकुलाः जनाः समागताः, यत्र पूर्वप्रधानमन्त्री अथ बांग्लादेशो नेशनलिस्ट पार्टी इत्यस्य अध्यक्षा बेगम खालिदा जिया इत्यस्याः राजकीय अन्त्येष्टिक्रिया जाता। बांग्लादेशस्य प्रथमा महिला प्रधानमन्त्री खालिदा जिया दीर्घकालात् रोगैः ग्रस्ता आसीत्। मंगलवासरे च सा दिवंगता। तस्याः नवाजे जनाजा इति कार्यक्रमः राष्ट्रिय संसद भवनस्य दक्षिण सभामण्डपे आयोजितः अभवत्, यस्मिन् मुख्य परामर्शकः प्रोफेसर मोहम्मद यूनुसः, अंतरिम सर्वकारस्य सदस्याः, अन्य राजनैतिक दलानां नेतारः, सशस्त्र सेना प्रमुखाश्च उपस्थिताः आसन्। भारतस्य विदेशमन्त्री डॉ एस जयशंकरेण सह नेपालस्य, श्रीलंकायाः, पाकिस्तानस्य, अन्यानां च दक्षिण पूर्व एशियायाः देशानां प्रतिनिधयः अपि अन्तिमं सम्मानं दातुं तत्र उपस्थिताः आसन्। संस्कृत वार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। केन्द्रीय माध्यमिक शिक्षा बोर्ड इति संस्थया अद्य 10-12 कक्षयोः बोर्ड परीक्षयोः संशोधित दिनाङ्कानां घोषणा कृतास्ति।
सीबीएसई इत्यनुसारं दशमवर्गस्य परीक्षा या पूर्वम् अग्रिम ख्रीष्टाब्दे मार्च मासस्य तृतीय दिनांकतः निर्धारिता आसीत् सा अधुना अग्रिम वर्षे मार्च मासस्य 11 दिनांकतः भविष्यति। प्रधानमन्त्री नरेन्द्रमोदी वर्यस्य प्रमुखः कार्यक्रमः परीक्षा पे चर्चा इति कार्यक्रमः ऐतिहासिकं सोपानं पारयत्, यत्र अद्यपर्यन्तं 3 कोट्यधिकानि पञ्जीकरणानि अभिलेखितानि सन्ति। शिक्षामन्त्रालयः अवदत् यत् सहभागितायाः परिमाणं परीक्षा पे चर्चा इत्यमुं यथार्थ जन आन्दोलनम् इति प्रकाशयति। कार्यक्रमस्य वर्धमान लोकप्रियतां प्रतिबिम्बयन् देशविदेशात् छात्राः, अभिभावकाः, शिक्षकाः च अत्यधिकं सहभागित्वं दर्शयन्तः सन्ति। रक्षामन्त्री राजनाथ सिंहः अद्य राममन्दिर संकुलस्य अन्नपूर्णा मन्दिरे ध्वजारोहणं कृत्वा प्राणप्रतिष्ठायाः द्वितीयवार्षिक्याः अवसरे पूजायां सम्मिलितः अभवत्। अत्रावसरे श्रीसिंहेन सह उत्तरप्रदेशस्य मुख्यमन्त्री योगी आदित्यनाथोऽपि आसीत्। राममन्दिर परिसरस्य 7 मन्दिरेषु अन्नपूर्णा मन्दिरम् अन्यतममस्ति। गतमासस्य 25 दिनांके प्रधानमन्त्रिणा नरेन्द्रमोदिना राममन्दिरस्य उपरि काषायध्वजारोहणं कृतमासीत्। रक्षा अनुसन्धान विकास संघटनम् इत्यनेन ओडिसा तटस्य समीपे एकेनैव प्रक्षेपकेण द्रुतगत्या 2 प्रलय प्रक्षेपास्त्रयोः सातत्य प्रक्षेपणं सफलतया कृतम्। उपयोक्तृ मूल्यांकन परीक्षणस्य भागरूपेण उड्डयन परीक्षणं कृतमासीत्। रक्षा मन्त्रालयेन उक्तं यत् उभेऽपि प्रक्षेपास्त्रे सर्वाण्यपि उड्डयन लक्ष्यानि साधयितुम् अपेक्षितं पथम् अनुसरति चण्डीपुरस्य एकीकृत परीक्षा क्षेत्रे सफलताम् अभजताम्। महाराष्ट्र राज्ये 6 प्रभागीयस्य नासिक सोलापुर अक्कलकोट मार्गस्य निर्माणाय आर्थिक कार्यमन्त्रीणां समितिः अनुमतिं दत्तवती। पादोन 400 परिमितः राजमार्गः प्रायः 1,120 कोटि रूप्यकाणां व्ययेन निर्मितः भविष्यति। नवदेहल्याम् अद्यतनस्य मन्त्रिमण्डलस्य निर्णयानां विषये प्रसारमाध्यमान् सम्बोधयन् सूचना प्रसारण मन्त्री अश्विनी वैष्णवः अवदत् यत् नासिक सोलापुर अक्कलकोट मार्ग प्रकल्पः नासिक अहिल्यानगर सोलापुर इत्यादीनां महत्वपूर्णानां क्षेत्रीय नगराणां कृते कुर्नूल नगरेण सह सम्पर्कं कल्पयिष्यतीति। प्रधानमन्त्री गतिशक्ति राष्ट्रिय बृहत् योजनायाः सिद्धान्तान्तर्गतम् एकीकृत परिवहन सौकर्याभिवृद्धये एतत् महत्वपूर्णं सोपानम् अस्तीति। आज नासिक से सोलापुर का कॉरिडोर अप्रूव हुआ है। ये कॉरिडोर कई बड़े शहरों को और कई बड़े इंडस्ट्रियल सेंटर्स को जोड़ेगा। 2 साल में इसका कंस्ट्रक्शन पूरा होगा। 374 किलोमीटर का प्रोजेक्ट है और 19,142 करोड़ रुपीस का इसमें इन्वेस्टमेंट होगा। ये प्रोजेक्ट नासिक और सोलापुर के बीच के डिस्टेंस को टाइम को सिग्निफिकेंटली रिड्यूस करेगा। बाय 14% डिस्टेंस रिड्यूस होगी और टाइम 45% रिड्यूस होगी बिटवीन चेन्नई एंड सूरत। केन्द्रीय मन्त्रिमण्डलेन ओडिसा राज्ये राजमार्ग संख्या 26 इत्यस्य परिष्काराय अपि आर्थिकानुमतिः प्रदत्ता। श्री वैष्णवः अवदत् यत् अस्य राजमार्गस्य उन्नयनेन गजपति, रायगढ़, कोरापुट इत्येतानि महत्वाधायिनी जनजातीय मण्डलानि महल्लाभं प्राप्स्यन्तीति। सर्वकारेण 100 मिलीग्राम इत्यतः अधिकानां निमेसुलाइड युक्तानां सर्वेषां मुखग्राह्यौषधीनां तत्क्षणप्रभावेन निर्माण, विक्रयण, वितरणं च निषिद्धम्। स्वास्थ्य परिवार मन्त्रालयेन राजपत्र अधिसूचनायाम् उक्तं यत् औषध तान्त्रिक परामर्श मण्डलस्य परामर्शेण एतत् कार्यं विहितमस्तीति। भारतीय रेल संस्थया स्वदेशी रूपेण परिकल्पितं निर्मितं च वन्दे भारत स्लीपर रेल इति यानस्य अन्तिमं द्रुतगति परीक्षणं सफलतया सम्पन्नम्। परीक्षणं च कोटा नगदाखण्डे कृतम्, यस्मिन् रेलयानं प्रतिघण्टानुसारम् अधिकतमं 80,100 किलोमीटर परिमितं वेगम् अवाप्नोत् इति वार्ताः।